श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ नमस्ते ते रुद्र रुद्रमन्यवे मन्यव उतो ते उतो इत्युतो त इषवे नमः नम इति नमः। नमस्ते ते अस्तु धन्वने बाहुभ्यामुत बाहुभ्यामिति बाहोभ्याम् उत ते नमः नम इति नमः। याते त इषुः शिवतमा शिवतमेति शिवतमा शिवम् बभूवते ते धनुरिति धनुः शिवा शरव्याय या तव तया नः नो रुद्रमृडयेति मृडय। याते ते रुद्र शिवा तनोरघोरा अपापकाशिनीत्यपापकाशिनीत्यपापकाशिनी तया नः तनुवा शन्तमया गिरिशन्तमयेति शन्तमया गिरिशन्तेति गिरिशन्त चाकशीहीति चाकशीः यामिषुम् गिरिशन्त हस्ते गिरिशन्तेति गिरिशन्त हस्ते बिभर्षि बिभर्षस्तवे अस्तव इत्यस्तवे शिवाङ्गिरित्रताम् गिरित्रेति गिरित्र ताम् कुरु माहि पुंसीः पुरुषम् जगदिति जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसीति वदामसि यथा नः सर्वमित् अयक्ष्मकुम् सुमना असत् सुमना इति सुमनाः असदित्यसत् अवोचदधिवक्ता प्रथमः अधिवक्तेत्यधिवक्ता प्रथमो दैव्याभिषकिति भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्य इति यातु धान्यः असौ यस्ताम्रो अरुणः अरुण उत बभ्रुः सुमङ्गल इति सुमङ्गलः ये च चेमाम् इमागुम्
रुद्र अभितः अभितो दिक्षु दिक्षु श्रिताः श्रितः सहस्रशः सहस्रशो वा सहस्रश इति सहस्रशः अवैषाम् एषा गुंहेडः हेड ईमहे ईमः इति महे असौ यः यो वसर्पति अवसर्पति नीलग्रीवः अवसर्पतीत्यवसर्पति नीलग्रीवो विलोहितः नीलग्रीव इति नीलग्रीवः विलोहित इति विलोहितः उतैनम् एनं गोपाः गोपा अदृशन् गोपा इति गोपाः अदृशन् अदृशन्नुदाहार्यः उदाहार्य इत्युदाहार्यः उतैनम् एनं विश्वाभूतानि भूतानि सह सदृष्टः दृष्टो मृडयाति नः न इति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय नीलग्रीवायेति नीलग्रीवाय सहस्राक्षाय मीढुषे सहस्राक्षायेति सहस्र अक्षाय मीढुष इति मीढुषे अथो इत्यथो ये अस्य सत्त्वानोऽहम् अहम् तेभ्यो अकरम् नम इति नमः प्रमुञ्च धन्वनस्त्वम् उभयोरार्त्नयोर्जामिति याश्च च ते हस्ते हस्त इषवः परा पराताः ता भगवो वप भगव इति भगवः वपेति वप अवतत्यधनुः अवतत्येत्यवतत्यधनुस्त्वम् त्वगुं सहस्राक्षशतेषु धे सहस्राक्षेति सहस्र अक्षशतेषु ध इति शत इषुधे निशीर्य शल्यानाम् निशीर्येति निशीर्य शल्यानाम् मुखा शिवः शिवो नः सुमनाः सुमना भव सुमना इति सुमनाः भवेति भव विज्जम् धनुः विज्जमिति विज्जम् धनुः कपर्दिनः कपर्दिनो विशल्यः विशल्यो बाणवान् विशल्य इति विशल्यः बाणवागुम् उत बाणवानिति बाणवान् उतेत्युत अनेशन्नस्य अस्येषवः इषव आभुः आभुरस्य अस्य निषङ्गतिः निषङ्गतिरिति निषङ्गतिः याते ते हेतिः हेतिर्मीढुष्टमा मीढुष्टमहस्ते मीढुष्टमेति मीढुः तमाहस्ते बभूव बभूवते ते धनुः धनुरिति धनुः तयास्मान्
अस्मानु विश्वतः विश्वतस्त्वं त्वमयक्ष्मया अयक्ष्मया परिभुज भुजेति भुज नमस्ते ते अस्तो अस्त्वायुधाय आयुधायानातताय अनातताय धृष्णवे अनाततायेत्यनातताय धृष्णव इति धृष्णवे उभाभ्यामुत उत ते नमः नमो बाहुभ्याम् बाहुभ्यां तव बाहुभ्यामिति बाहोभ्यां तव धन्वने धन्वन इति धन्वने परिते ते धन्वनः धन्वनो हेतिः हेतिरस्मान् अस्मान् वृणक्तो वृणक्तो विश्वतः विश्वत इति विश्वतः अथो यः अथो इत्यथो य इषुधिः इषुधिस्तव इषुधिरिति इषुधिः तवारे आरे अस्मत् अस्मन्नि निधेहि धेहि तं तमिति तम् नमो हिरण्यबाहवे हिरण्यबाहवे सेनान्ये हिरण्यबाहव इति हिरण्यबाहवे सेनान्ये दिशाम् सेनान्य इति सेनान्ये दिशाञ्च च पतये पतये नमः नमो नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यः पशूनाम् हरिकेशेभ्य इति हरिकेशेभ्यः पशूनाम् पतये पतये नमः नमो नमः नमः सस्पिञ्जराय सस्पिञ्जराय द्विषीमते द्विषीमते पथीनाम् द्विषीमत इति द्विषीमते पथीनाम् पतये पतये नमः नमो नमः नमो बभ्रुषाय बभ्रुषाय विव्याधिने विव्याधिने नानाम् विव्याधिन इति विव्याधिने अन्नानाम् पतये पतये नमः नमो नमः नमो हरिकेशाय हरिकेशायोपवीतिने हरिकेशायेति हरिकेशाय उपवीतिने पुष्टानाम् उपवीतिन इत्युपवीतिने पुष्टानाम् पतये पतये नमः नमो नमः नमो भवस्य भवस्य हेत्यै हेत्यै जगताम् जगताम् पतये पतये नमः नमो नमः नमो रुद्राय रुद्राय तताविने आतताविने क्षेत्राणाम् आतताविन इत्या तताविने क्षेत्राणाम् पतये पतये नमः नमो नमः नमः सूताय सूताय हन्त्याय अहन्त्याय वनानाम् वनानाम् पतये पतये नमः नमो नमः नमो रोहिताय रोहिताय स्थपतये स्थपतये वृक्षाणाम् वृक्षाणाम् पतये पतये नमः नमो नमः नमो मन्त्रिणे मन्त्रिणे वाणिजाय वाणिजाय कक्षाणाम् कक्षाणाम् पतये पतये नमः
नमो नमः नमो भुवन्तये भुवन्तये वारिवस्कृताय वारिवस्कृताय औषधीनाम् वारिवस्कृतायेति वारिवः कृताय ओषधीनाम् पतये पतये नमः नमो नमः नम उच्चैर्घोषाय उच्चैर्घोषाय क्रन्दयते उच्चैर्घोषायेत्युच्चैः घोषाय आक्रन्दयते पत्तीनाम् आक्रन्दयत इत्याक्रन्दयते पत्तीनाम् पतये पतये नमः नमो नमः नमः कृत्स्नवीताय कृत्स्नवीताय धावते कृत्स्नवीतायेति कृत्स्नवीताय धावते सत्त्वनाम् सत्त्वनाम् पतये पतये नमः नम इति नमः ॐ नमः सहमानाय सहमानाय निव्याधिने निव्याधिन आव्याधिनीनाम् निव्याधिन इति निव्याधिने आव्याधिनीनाम् पतये आव्याधिनीनामित्याव्याधिनीनाम् पतये नमः नमो नमः नमः ककुभाय ककुभाय निषङ्गिणे निषङ्गिणे स्तेनानाम् निषङ्गिण इति निसङ्गिने स्तेनानाम् पतये पतये नमः नमो नमः नमो निषङ्गिणे निषङ्गिण इषुधिमते निषङ्गिण इति निसङ्गिणे इषुधिमते तस्कराणाम् इषुधिमत इति इषुधिमते तस्कराणाम् पतये पतये नमः नमो नमः नमो वञ्चते वञ्चते परिवञ्चते परिवञ्चते स्थायोनाम् परिवञ्चत इति परिवञ्चते स्थायोनाम् पतये पतये नमः नमो नमः नमो निचेरवे निचेरवे परिचराय निचेरव इति निचेरवे परिचरायारण्यानाम् परिचरायेति परिचराय अरण्यानाम् पतये पतये नमः नमो नमः नमः सृगाविभ्यः सृगाविभ्यो जिघाकुंसद्भ्यः सृगाविभ्य इति सृगाविभ्यः जिघाकुंसद्भ्यो मुष्णताम् जिघाकुंसद्भ्य इति जिघाकुंसद्भ्यः मुष्णताम् पतये पतये नमः नमो नमः नमोऽसिमद्भ्यः असिमद्भ्यो नक्तम् असिमद्भ्य इत्यसिमद्भ्यः नक्तम् चरद्भ्यः चरद्भ्यः प्रकृन्तानाम् चरद्भ्य इति चरद्भ्यः प्रकृन्तानाम् पतये प्रकृन्तानामिति प्रकृन्तानाम् पतये नमः नमो नमः नम उष्णीषिणे उष्णीषिणे गिरिचराय गिरिचराय कुलुञ्चानाम् गिरिचरायेति गिरिचराय कुलुञ्चानाम् पतये पतये नमः नमो नमः नम इषुमद्भ्यः इषुमद्भ्यो धन्वाविभ्यः इषुमद्भ्य इति इषुमद्भ्यः धन्वाविभ्यश्च धन्वाविभ्य इति धन्वाविभ्यः च वः वो नमः नमो नमः नम आतन्वानेभ्यः आतन्वानेभ्यः प्रतिदधानेभ्यः आतन्वानेभ्य इत्यतन्वानेभ्यः प्रतिदधानेभ्यश्च
प्रतिदधानेभ्य इति प्रतिदधानेभ्यः च वः वो नमः नमो नमः नम आयच्छद्भ्यः आयच्छद्भ्यो विसृजद्भ्यः आयच्छद्भ्य इत्यायच्छद्भ्यः विसृजद्भ्यश्च विसृजद्भ्य इति विसृजद्भ्यः च वः वो नमः नमो नमः नमोऽस्यद्भ्यः अस्यद्भ्यो विद्यद्भ्यः अस्यद्भ्य इत्यस्यद्भ्यः विद्यद्भ्यश्च विद्यद्भ्य इति विद्यद्भ्यः च वः वो नमः नमो नमः नम आसीनेभ्यः आसीनेभ्यः शयानेभ्यः शयानेभ्यश्च च वः वो नमः नमो नमः नमः स्वपद्भ्यः स्वपद्भ्यो जाग्रद्भ्यः स्वपद्भ्य इति स्वपद्भ्यः जाग्रद्भ्यश्च जाग्रद्भ्य इति जाग्रद्भ्यः च वः वो नमः नमो नमः नमस्तिष्ठद्भ्यः तिष्ठद्भ्यो धावद्भ्यः तिष्ठद्भ्य इति तिष्ठद्भ्यः धावद्भ्यश्च धावद्भ्य इति धावद्भ्यः च वः वो नमः नमो नमः नमः सभाभ्यः सभाभ्यः सभापतिभ्यः सभापतिभ्यश्च सभापतिभ्य इति सभापतिभ्यः च वः वो नमः नमो नमः नमो अश्वेभ्यः अश्वेभ्योऽश्वपतिभ्यः अश्वपतिभ्यश्च अश्वपतिभ्य इत्यश्वपतिभ्यः च वः वो नमः नम इति नमः ॐ नम आव्याधिनीभ्यः आव्याधिनीभ्यो विविध्यन्तीभ्यः आव्याधिनीभ्य इत्याव्याधिनीभ्यः विविध्यन्तीभ्यश्च विविध्यन्तीभ्य इति विविध्यन्तीभ्यः च वः वो नमः नमो नमः नम उगणाभ्यः उगणाभ्यस्त्रिगुंहतीभ्यः त्रिगुंहतीभ्यश्च च वः वो नमः नमो नमः नमो गृत्सेभ्यः गृत्सेभ्यो गृत्सपतिभ्यः गृत्सपतिभ्यश्च गृत्सपतिभ्य इति गृत्सपतिभ्यः च वः वो नमः नमो नमः नमो व्रातेभ्यः व्रातेभ्यो व्रातपतिभ्यः व्रातपतिभ्यश्च व्रातपतिभ्य इति व्रातपतिभ्यः च वः वो नमः नमो नमः नमो गणेभ्यः गणेभ्यो गणपतिभ्यः गणपतिभ्यश्च गणपतिभ्य इति गणपतिभ्यः च वः वो नमः नमो नमः नमो विरूपेभ्यः विरूपेभ्यो विश्वरूपेभ्यः विरूपेभ्य इति विरूपेभ्यः विश्वरूपेभ्यश्च विश्वरूपेभ्य इति विश्वरूपेभ्यः च वः वो नमः नमो नमः नमो महद्भ्यः महद्भ्यः क्षुल्लकेभ्यः महद्भ्य इति महद्भ्यः क्षुल्लकेभ्यश्च च वः वो नमः नमो नमः नमो रथिभ्यः रथिभ्यो रथेभ्यः रथिभ्य इति रथिभ्यः रथेभ्यश्च च वः वो नमः नमो नमः नमो रथेभ्यः रथेभ्यो रथपतिभ्यः रथपतिभ्यश्च रथपतिभ्य इति रथपतिभ्यः
च वः वो नमः नमो नमः नमः सेनाभ्यः सेनाभ्यः सेनानिभ्यः सेनानिभ्यश्च सेनानिभ्य इति सेनानीभ्यः च वः वो नमः नमो नमः नमः क्षत्रुभ्यः क्षत्रुभ्यः सङ्ग्रहीतृभ्यः क्षत्रुभ्य इति क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च सङ्ग्रहीतृभ्य इति सङ्ग्रहीतृभ्यः च वः वो नमः नमो नमः नमस्तक्षभ्यः तक्षभ्यो रथकारेभ्यः तक्षभ्य इति तक्षभ्यः रथकारेभ्यश्च रथकारेभ्य इति रथकारेभ्यः च वः वो नमः नमो नमः नमः कुलालेभ्यः कुलालेभ्यः कर्मारेभ्यः कर्मारेभ्यश्च च वः वो नमः नमो नमः नमः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यः निषादेभ्यश्च च वः वो नमः नमो नमः नमः इषुकृद्भ्यः इषुकृद्भ्यो धन्वकृद्भ्यः इषुकृद्भ्य इति इषुकृतभ्यः धन्वकृद्भ्यश्च धन्वकृद्भ्य इति धन्वकृतभ्यः च वः वो नमः नमो नमः नमो मृगयुभ्यः मृगयुभ्यः श्वनिभ्यः मृगयुभ्य इति मृगयुभ्यः श्वनिभ्यश्च श्वनिभ्य इति श्वनिभ्यः च वः वो नमः नमो नमः नमः श्वभ्यः श्वभ्यः श्वपतिभ्यः श्वभ्य इति श्वभ्यः श्वपतिभ्यश्च स्वपतिभ्य इति स्वपतिभ्यः च वः वो नमः नमः इति नमः ॐ नमो भवाय भवाय च रुद्राय रुद्राय च नमः नमः शर्वाय शर्वाय च पशुपतये पशुपतये च पशुपतय इति पशुपतये च नमः नमो नीलग्रीवाय नीलग्रीवाय च नीलग्रीवायेति नीलग्रीवाय च शितिकण्ठाय शितिकण्ठाय च शितिकण्ठायेति शितिकण्ठाय च नमः नमः कबर्दिने कबर्दिने च व्युप्तकेशाय व्युप्तकेशाय च व्युप्तकेशायेति व्युप्तकेशाय च नमः नमः सहस्राक्षाय सहस्राक्षाय च सहस्राक्षायेति सहस्र अक्षाय च शतधन्वने शतधन्वने च शतधन्वन इति शतधन्वने च नमः नमो गिरिशाय गिरिशाय च शिपिविष्टाय शिपिविष्टाय च शिपिविष्टायेति शिपिविष्टाय च नमः नमो मीढुष्टमाय मीढुष्टमाय च मीढुष्टमायेति मीढुः तमाय चेषुमते इषुमते च इषुमत इति इषुमते च नमः नमो ह्रस्वाय ह्रस्वाय च वामनाय वामनाय च नमः नमो बृहते बृहते च वर्षीयसे वर्षीयसे च नमः नमो वृद्धाय वृद्धाय च संवृध्वने संवृध्वने च संवृध्वन इति संवृध्वने च नमः
नमो अग्र्याय अग्र्याय च प्रथमाय प्रथमाय च नमः नम आशवे आशवे चाजिराय अजिराय च नमः नमः शीघ्रियाय शीघ्रियाय च शीभ्याय शीभ्याय च नमः नम ऊर्म्याय ऊर्म्याय चावस्वन्याय अवस्वन्याय च अवस्वन्यायेत्यवस्वन्याय च नमः नमः स्रोतस्याय स्रोतस्याय च द्वीप्याय द्वीप्याय च चेति च ॐ नमो ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय कनिष्ठाय च नमः नमः पूर्वजाय पूर्वजाय च पूर्वजायेति पूर्वजाय चापरजाय अपरजाय च अपरजायेत्यपरजाय च नमः नमो मध्यमाय मध्यमाय च चापगल्भाय अपगल्भाय च अपगल्भायेत्यपगल्भाय च नमः नमो जघन्याय जघन्याय च बुद्ध्रियाय बुद्ध्रियाय च नमः नमः सोऽभ्याय सोऽभ्याय च प्रतिसर्याय प्रतिसर्याय च प्रतिसर्यायेति प्रतिसर्याय च नमः नमो याम्याय याम्याय च क्षेम्याय क्षेम्याय च नमः नम उर्वर्याय उर्वर्याय च खल्याय खल्याय च नमः नमः श्लोक्याय श्लोक्याय च चावसान्याय अवसान्याय च अवसान्यायेत्यवसान्याय च नमः नमो वन्याय वन्याय च कक्षाय कक्षाय च नमः नमः श्रवाय श्रवाय च प्रतिश्रवाय प्रतिश्रवाय च प्रतिश्रवायेति प्रतिश्रवाय च नमः नम आशुषेणाय आशुषेणाय च आशुषेणायेत्याशु सेनाय चाशुरथाय आशुरथाय च आशुरथायेत्याशु रथाय च नमः नमः शूराय शूराय च चावभिन्दते अवभिन्दते च अवभिन्दत इत्यवभिन्दते च नमः नमो वर्मिणे वर्मिणे च वरूथिने वरूथिने च नमः नमो बिल्मिने बिल्मिने च कवचिने कवचिने च नमः नमः श्रुताय श्रुताय च श्रुतसेनाय श्रुतसेनाय च श्रुतसेनायेति श्रुतसेनाय चेति च ॐ नमो दुन्दुभ्याय दुन्दुभ्याय च चाहनन्याय आहनन्याय च आहनन्यायेत्याहनन्याय च नमः नमो धृष्णवे धृष्णवे च प्रमृषाय प्रमृषाय च प्रमृषायेति प्रमृषाय च
च नमः नमो दूताय दूताय च प्रहिताय प्रहिताय च प्रहितायेति प्रहिताय च नमः नमो निषङ्गिणे निषङ्गिणे च निषङ्गिण इति निसङ्गिने चेषुधिमते इषुधिमते च इषुधिमत इति इषुधिमते च नमः नमस्तीक्ष्णेषवे तीक्ष्णेषवे च तीक्ष्णेषव इति तीक्ष्णा इषवे चायुधिने आयुधिने च नमः नमः स्वायुधाय स्वायुधाय च स्वायुधायेति सु आयुधाय च सुधन्वने सुधन्वने च सुधन्वन इति सुधन्वने च नमः नमः श्रुत्याय श्रुत्याय च पथ्याय पथ्याय च नमः नमः काट्याय काट्याय च नीप्याय नीप्याय च नमः नमः सूद्याय सूद्याय च सरस्याय सरस्याय च नमः नमो नाद्याय नाद्याय च वैशन्ताय वैशन्ताय च नमः नमः कूप्याय कूप्याय च चावट्याय अवट्याय च नमः नमो वर्षाय वर्षाय च चावर्षाय अवर्षाय च नमः नमो मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च विद्युत्यायेति विद्युत्याय च नमः नमः ईध्रियाय ईध्रियाय च चातप्याय आतप्याय च आतप्यायेत्यातप्याय च नमः नमो वात्याय वात्याय च रेश्मियाय रेश्मियाय च नमः नमो वास्तव्याय वास्तव्याय च वास्तुपाय वास्तुपाय च वास्तुपायेति वास्तुपाय चेति च ॐ हर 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 नमः सोमाय सोमाय च रुद्राय रुद्राय च नमः नमस्ताम्राय ताम्राय च चारुणाय अरुणाय च नमः नमः शङ्गाय शङ्गाय च पशुपतये पशुपतये च पशुपतय इति पशुपतये च नमः नमः उग्राय उग्राय च भीमाय भीमाय च नमः नमो अग्रे वधाय अग्रे वधाय च अग्रे वधायेत्यग्रे वधाय च दूरे वधाय दूरे वधाय च दूरे वधायेति दूरे वधाय च नमः नमो हन्त्रे हन्त्रे च हनीयसे हनीयसे च नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यो नमः हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराय ताराय नमः नमः शम्भवे शम्भवे च शम्भव इति
भवे च मयो भवे मयो भवे च मयो भव इति मयः भवे च नमः नमः शङ्कराय शङ्कराय च शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्करायेति मयः कराय च नमः नमः शिवाय शिवाय च शिवतराय शिवतराय च शिवतरायेति शिवतराय च नमः नमस्तीर्थ्याय तीर्थ्याय च कूल्याय कूल्याय च नमः नमः पार्याय पार्याय च चावार्याय अवार्याय च नमः नमः प्रतरणाय प्रतरणाय च प्रतरणायेति प्रतरणाय चोत्तरणाय उत्तरणाय च उत्तरणायेत्युतोत्तरणाय च नमः नमः आतार्याय आतार्याय च आतार्यायेत्यातार्याय चालाद्याय आलाद्याय च आलाद्यायेत्यालाद्याय च नमः नमः षष्प्याय षष्प्याय च फेन्याय फेन्याय च नमः नमः सिकत्याय सिकत्याय च प्रवाह्याय प्रवाह्याय च प्रवाह्यायेति प्रवाह्याय चेति च ॐ नमः हिरण्याय हिरण्याय च प्रपथ्याय प्रपथ्याय च प्रपथ्यायेति प्रपथ्याय च नमः नमः कुगुंशिलाय कुगुंशिलाय च क्षयणाय क्षयणाय च नमः नमः कपर्दिने कपर्दिने च पुलस्तये पुलस्तये च नमः नमो गोष्ठ्याय गोष्ठ्याय च गोष्ठ्यायेति गोष्ठ्याय च गृह्याय गृह्याय च नमः नमस्तल्प्याय तल्प्याय च गेह्याय गेह्याय च नमः नमः काट्याय काट्याय च गह्वरेष्ठाय गह्वरेष्ठाय च गह्वरेष्ठायेति गह्वरे स्थाय च नमः नमो हृदयाय हृदयाय च निवेष्प्याय निवेष्प्याय च निवेष्प्यायेति निवेष्प्याय च नमः नमः पागुंसव्याय पागुंसव्याय च रजस्याय रजस्याय च नमः नमः शुष्क्याय शुष्क्याय च हरिद्याय हरिद्याय च नमः नमो लोप्याय लोप्याय च चोलप्याय उलप्याय च नमः नमः ऊर्व्याय ऊर्व्याय च सूर्म्याय सूर्म्याय च नमः नमः पर्ण्याय पर्ण्याय च पर्णशद्याय पर्णशद्याय च पर्णशद्यायेति पर्णशद्याय च नमः नमोपगुरमाणाय अपगुरमाणाय च अपगुरमाणायेत्यपगुरमाणाय
चाभिघ्नते अभिघ्नते च अभिघ्नत इत्यभिघ्नते च नमः नम आख्यदते आख्यदते च आख्यदत इत्याख्यदते च प्रख्यदते प्रख्यदते च प्रख्यदत इति प्रख्यदते च नमः नमो वः वः किरिकेभ्यः किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयेभ्यो नमः नमो विक्षेणकेभ्यः विक्षेणकेभ्यो नमः विक्षेणकेभ्य इति विक्षेणकेभ्यः नमो विचिन्वत्केभ्यः विचिन्वत्केभ्यो नमः विचिन्वत्केभ्य इति विचिन्वत्केभ्यः नमः आनिर्हतेभ्यः आनिर्हतेभ्यो नमः आनिर्हतेभ्य इत्यानिः हतेभ्यः नमः आमीवत्केभ्यः आमीवत्केभ्य इत्यामीवत्केभ्यः ॐ द्रौपे अन्धसः अन्धसस्पते पते दरिद्रत दरिद्रन्नीललोहित नीललोहितेति नीललोहित येषाम् पुरुषाणामेषाम् येषाम् पशूनाम् माभेः भेर्मा मारः अरोमो मो येषाम् मो इति मो येषाम् किञ्चन ममत आममदित्याममत याते ते रुद्र शिवा तनोः शिवा विश्वाह भेषजीति विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नः नो मृड जीवसे जीवस इति जीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय क्षयद्वीरायेति क्षयत् वीराय प्रभरामहे मतिमिति मतिम् यथा नः शमसत् असद्विपदे द्विपदे चतुष्पदे द्विपद इति द्विपदे चतुष्पदे विश्वम् चतुष्पद इति चतुःपदे विश्वम् पुष्टम् ग्रामे अनातुरमित्यनातुरम् मृडानः नो रुद्रोत उत नः नो मयस्कृधि क्षयद्वीराय नमस क्षयद्वीरायेति क्षयत् वीराय नमसा विधेमते त इति ते यच्छम् शञ्च च योश्च च मनुरायजे आयजे पिता आयज इत्यायजे पिता तदश्याम तव रुद्र प्रणीताविति प्रानीतौ मानः नो महान्तम्
महान्तमुत उत मानः नो अर्भकम् मानः न उक्षन्तम् उक्षन्तमुत उत मानः न उक्षितम् उक्षितमित्युक्षितम् मानः नो वधीः पितरम् मोत उत मातरम् प्रियाः मानः नस्तनुवः तनुवो रुद्ररीरिषः रीरिष इति रीरिषः मानः नस्तोके तनये मानः न आयुषि मानः नो गोषु मानः नो अश्वेषु रीरिषः रीरिष इति रीरिषः मानः नो रुद्रभामितः भामितो वधीर्हविष्मन्तः नमसा विधेमते तयिति ते आरात्ते ते गोघ्न उत गोघ्न इति गोघ्ने उत पूरुषघ्ने क्षयद्वीराय पूरुषघ्न इति पूरुषघ्ने क्षयद्वीराय सुम्नम् क्षयद्वीरायेति क्षयत् वीराय सुम्नमस्मे अस्मे इत्यस्मे ते अस्तु अस्त्वित्यस्तु रक्षा च नः नो अधि च देव ब्रूह्यथ अथा च नः शर्म यच्छद्विबर्ह इति द्विबर्हाः स्तुहि श्रुतम् गर्तसदं युवानम् गर्तसदमिति गर्तसदम् युवानम् मृगन्न न भीममुपहत्रुमुग्रम् उग्रमित्युग्रम् मृडा जरित्रे रुद्रस्तवानः स्तवानो अन्यन्ते ते अस्मन्नि निवपन्तु सेनाः सेना इति सेनाः परिणः नो रुद्रस्य हेतिः हेतिर्वृणक्तो परिद्वेषस्य दुर्मतिः दुर्मतिरघायोः दुर्मतिरिति दुःमतिः अघायोरित्यघायोः मघवद्भ्यस्तनुष्व मघवद्भ्य इति मघवद्भ्यः तनुष्वमीढ्वः मीढ्वस्तोकाय तनयाय मृडयेति मृडय मीढुष्टमशिवतमा मीढुष्टमेति मीढुः तमा शिवतम शिवः शिवतमेति शिव तमा शिवो नः सुमना भव सुमना इति सुमनाः भवेति
परमे वृक्षे वृक्ष आयुधम् आयुधम् निधाय कृत्यम् निधायेति निधाय कृत्यम् वसानः वसन आचर चर पिनाकम् बिभ्रत आगहि गहीति गहि विकिरिद विलोहित विकिरिदेति विकिरिद विलोहित नमः विलोहितेति विलोहित नमस्ते ते अस्तु भगवः भगव इति भगवः यास्ते ते सहस्रगुं हेतयः हेतयोऽन्यम् अन्यमस्मत् अस्मन्नि निवपन्तु वपन्तु ताः ता इति ताः सहस्राणि सहस्रधा बाहुवोः सहस्रधेति सहस्रधा बाहुवोस्तव तव हेतयः हेतय इति हेतयः तासामीशानः ईशानो भगवः पराचीना भगव इति भगवः पराचीना मुखा गृधीति गृधी ॐ सहस्राणि सहस्रशः सहस्रशो ये सहस्रश इति सहस्रशः ये रुद्र भूम्यामिति भूम्याम् तेषाकुं सहस्रयोजने वा सहस्रयोजन इति सहस्रयोजने अवधन्वानि धन्वानि तन्नसीति तन्नसि अस्मिन्महति अर्णवेऽन्तरिक्षे भव अधीत्यधि नीलग्रीवशितिकण्ठः नीलग्रीवा इति नीलग्रीवाः शितिकण्ठ शर्वाः शितिकण्ठ इति शितिकण्ठः शर्व अधः क्षमाचर इति क्षमाचरः नीलग्रीवशितिकण्ठः नीलग्रीवा इति नीलग्रीवाः शितिकण्ठादिवम् शितिकण्ठ इति शितिकण्ठः दिवगुं रुद्र उपश्रितः इत्युपश्रितः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः नीलग्रीवा इति नीलग्रीवाः विलोहिता इति विलोहिताः ये भूतानामधिपतयो विशिखासः अधिपतय इत्यधिपतयः विशिखासः कपद्दिनः विशिखास इति विशिखासः कपद्दिन इति कपद्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विविध्यन्तीति विविध्यन्ति पात्रेषु पिबतो जनानिति जनान् ये पथिरक्षय ऐलभृतः पथिरक्षय इति पथिरक्षयः ऐलभृत यौयुधः
यौयुध इति यौयुधः ये तीर्थानि तीर्थानि प्रचरन्ति प्रचरन्ति सृकावन्तः प्रचरन्तीति प्रचरन्ति सृकावन्तो निषङ्गिणः सृकावन्त इति सृकावन्तः निषङ्गिण इति निसङ्गिनः य एतावन्तः एतावन्तश्च च भूयागुंसः भूयागुंसश्च च दिशः दिशो रुद्राः रुद्रा वितस्थिरे वितस्थिर इति वितस्थिरे तेषागुं सहस्रयोजने सहस्रयोजने वा सहस्रयोजन इति सहस्रयोजने अवधन्वानि धन्वानि तन्नसि तन्नसीति तन्नसि नमो रुद्रेभ्यः रुद्रेभ्यो ये ये पृथिव्यां पृथिव्यां ये अन्तरिक्षे अन्तरिक्षे ये दिवि दिवि येषामन्नम् अन्नं वातः वातो वर्षम् वर्षमिषवः इषवस्तेभ्यः तेभ्यो दश दश प्राचीः प्राचीर्दश दश दक्षिणा दक्षिणा दश दश प्रतीचीः प्रतीचीर्दश दशोदीचीः उदीचीर्दश दशोर्ध्वाः ऊर्ध्वास्तेभ्यः तेभ्यो नमः नमस्ते ते नः नो मृडयन्तो मृडयन्तु ते तेयं यन्विष्मः विष्मो यः यश्च च नः नो द्वेष्टि द्वेष्टितं तं वः वो जम्भे जम्भे दधामि दधामीति दधामि ॐ शान्तिः शान्तिः शान्तिः।